न्दनसः उद्वक्षो देवैति परमो मन्त्रः पाणिरक्षोभ्यैत्रम् तिषामासामसामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्मन्तः श्रीविश्वरूप इति ध्यानम्

विष्णवे ैवेशद्वम् च कृषकिरीटकुण्डलम् चतुर्भुजम् छायायाम् पारिता तस्या नेम सिंहासनो वय आसीनम् श्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम्

परं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनन्तमो दुरादर्श कृतज्ञ कृतिरात्मः सुरेश शरणं शर्मा विश्वरेता प्रजा भवः आह

सर्वो दृतात्मा नियमो यमः वेदो वैद्यम् सदाय

आवर्तनो निवृतात्मा संकृतः प्रमर्तनः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वः सत्कर्ता सकृतः साधुर्जन्मो नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृचुचिः सिद्धार्थल्प

शिकंद्रे नमचोरुचा प्रोधा प्रोधक्रुपरा प्राप्ता बाहुर महि दरा आचं अप्रदि कप्राण प्राण दोवा सवाल रा अपामिर्य देशाना अप्रमत्त प्रदिष्ट रा संधसंधल धरोदुर्यो वरदोवायुवा मना पासुदेवो भगवानु राधि रे रुप्रण्ड रा अशोकस्तार नेतार शूरेश शूरेज

परमेश्वरः करणं कारणं कर्ता विकर्ता रघनो भूः व्यवसायो व्यवस्थानं संस्थानस्थानं दोध्रुवः परद्विपरमस्पष्टं सुष्टं पुष्टं सुवेक्षणं भम रामोदिरामो निर्गतो मार्तो नेयो नयोनेह वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणं प्राणदप्रणव

आओदी पाम्स yapmış तर्मक्षाम स्वर्यान यख्ण घो मह्यित्यच्याप्रतसा त्रम्सताइ़्न गर्वदर्षिन आग्मासल नानAmukतójाव सुरक, सुम्कर, सुक्ष्म सुपोषा, सुकद, सुरु मानो हरोचित स्रोथो भीग, भावु कुदैरिं契 व

महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीतो महाशृङ्गकृता च महावराहो गोविन्द सुरेण कनकान्ती कुविरो कीरो गहनौ गुप्तश्चक्रकथा

अनिरुद्धो प्रतिरतम् प्रद्युम् लोमित विक्रमः शौरिजनेश्वरः कामदेव कामपाल कामीकान्तकृतागमः अहिर्देशवृष्णो देवो नो धनञ्जयः ब्रह्मण्यो ब्रह्म गुरुब्रह्मा ब्रह्म

सर निर्मा सक्रेन दर्परोजिश्वू मूर्तिर मूर्तिमा एको मूर्तिर व्यक्त शतमूर्तिशतान सविपद लोकबन्धुर्लोकनाथ मातोत्तवर्णवर्णो हेमाङ्गो वराङ्गी वीरताून्यो मृताशीलचलश्चलः अमानीमानतो मान्यो लोकस्वामी त्रिलोक सुमेधामे रजो धन्यः सत्यमेधा धराधरः तेजोवृषो दिपितर

Show yourself a

प्रशो दवेरात्मा इति शोव्यादि शोदिषहा अनातेव तु लक्ष्मी सुवीरो कंस प्रश्नो न बिपड़ जनन भदे आधार ீதாம் பிரீதம் மஞ்சூர் கை பட்தே

सुदेवात्मकान्याहुः क्षेत्रज्ञवाहाभूतानि दातवः जङ्गमाचर्मश्चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साम्यम् बीजाशिल्पादिकसा च वेदाशास्त्राणि पटे देट्चे गुरुशा स्वेया राक्तु स्वानिचा विश्वेश्वरम

ഈശ്വരോ <muchas> വാച